ॐ अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुप्छन्दः सीताशक्तिः श्रीमान् हनुमान् कीलकं श्रीरामचन्द्रप्रीत्यर्थे रामरक्षास्तोत्र पाठे विनियोगः। ध्यानं ध्यायेदाजानुबाहुं धृतशरधनुषं पद्मपद्मासनस्थं पीतं वासोवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारुणसीता मुखकमलमिल्लोचनं नीरदाभां नानालङ्कारदीप्तं दधतमरुडामण्डलं रामचन्द्रं स्तोत्रं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं यथा मुकुटमण्डितं शशितूर्णधनुर्वाणापाणिं नक्तचरान्तकं स्वलीलया जगत्रातुरमाविर्भुजमजं विभुं रामरक्षां पठित्प्राज्ञाः पापाग्निं सर्वकामदां शिरो मे राघवः पातु भालं दशरथात्मजः कौसल्यो दृशो पातु विश्वामित्रप्रियः सुतिः घ्राणं पातु मखत्राता मुखं सौमित्रशिवत्सलः जिह्वां विद्यानिधिः पातु कंठं भरतवन्दितः स्कन्धौ दिव्यायुधा पातु भुजौ भगणेशकार्मकः करौ सीतापतिः पातु हृदयं जामदग्नजेत् मध्यं पातु घरध्वंसी नाभिं जामवदाश्रयाः सुग्रीवे शाकटी पातु सत्थनी हनुमत्प्रभो ओरो रघुत्तमः पातु रक्षाकुलविनाशकृत् जानुनी सेतुकृत् पातु जङ्घेः दशमुखात्मकः पादौ विभीषणाश्रीदः पातु रामखिलं वपुः एतां रामवलोपेतां रक्षां यः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलभ्योमचारिणः छन्दचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं भुक्तिं च विन्दति जगज्जैत्रेण मन्त्रेण रामनक्षामि रक्षितं या कण्ठे धारयेतस्या क्रस्थाः सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् आव्याताभिज्ञः सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने रामरक्षामि मां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रिलोकानां रामः श्रीमान् सनः प्रभो तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चीरकृष्णाञ्जनाम्बरौ फलमूलौ सिनौदान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्तौ भ्रातरौ रामलक्ष्मणौ शरण्ये सर्वसत्त्वानां ज्येष्ठौ सर्वधनुष्वतां रक्षाकुलनिहन्तारौ त्रायेतां नौ रघुत्तमौ आत्तसज्जधनुषा विशिष्टसा वत्सया सङ्गिनौ लक्षणाय रामलक्ष्मणः विग्रहः पथिव सदैव गच्छतां सन्नद्धा कवची कर्की चापवाणधरो युवा गच्छन् मनोरथान्नश्च रामः पातु सलक्षणः रामो दाशरथी शूरो लक्ष्मणो नुचरो बली काकुत्स्थापुरुषापूर्णा कौसल्यो रघुत्तमः वेदान्तवेदो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमान् प्रमेयपराक्रमः इत्येतानि जपन्नित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति निसंशयः रामं दुर्वालश्यामं पद्माक्षं पीतवासं स्तुवन्ति नावेणैर्ते संसारिणो नरः रामं लक्ष्मणं पूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुरुनिधं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तिमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रामणारिं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय श्रीसीतायाः पतये नमः। श्रीराम राम रघुनंदन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम
राम राम श्रीराम राम शरणं भो राम राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गणामि श्रीरामचन्द्रचरणौ शिरसा नमामि रामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्मै रामचन्द्रो दयालुर्ज्ञानं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्या वामे च जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयोख्यमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदापमहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं भर्जनं भवभीजानां भर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहिता निशाचरचमू रामाय तस्मै नमः रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम मामुद्धरम् रामे रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने इति बुधकौशिक मुनिविरचितं श्रीराम रक्षा स्तोत्रं संपूर्णं सियावर रामचंद्र की जय।